नमस्कारः शुभसन्ध्या मित्राणि। तो शिक्षाशास्त्री प्रवेशपरीक्षा विंशति द्वाविंशति निमित्तम् एक छात्राः खलु सिद्धतां कुर्वन्ति तेषां कृते एव अद्यतनसत्रमस्ति। सत्रे वयं चर्चां कुर्मः शिक्षण अभिरुचिसम्पर्के। अत्र तृतीयसत्रे वयं पुनश्च 40 प्रश्नानां क्षम्यतां 30 प्रश्नानां विषये एव पुनश्च अद्यापि चर्चां कुर्मः एव। अनन्तरं श्वः आरभ्य पुनः एव व्याकरणसम्पर्के एव आलोचनं प्रारम्भं कुर्मः एव। एवं प्रकारेण भागं कृत्वा प्रत्यहम् अध्ययनं कुर्मः। व्याकरणसम्पर्के परिभाषाप्रकरणविषये चर्चा सञ्जाता। यदि भवन्तः तद् न दृष्टवन्तः उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, अत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। तत्र वीडियो द्वयम् अस्ति, तत्र सम्पूर्णपरिभाषाप्रकरणम् उल्लिखितम् अस्ति। श्वः आरभ्य सन्धिविषये चर्चां कुर्मः एव। पुनश्च अग्रिमसत्रे सामान्यज्ञानं विषये अपि पुनश्च संस्कृतवाङ्मयविषये अपि चर्चां कुर्मः एव। प्रारम्भं कुर्मः शिक्षण अभिरुचिसम्पर्के तृतीयभागे। पुनश्च 30 प्रश्नान् अपि पश्यामः एव। क्षम्यतां, 40 एव भवतु। प्रथमप्रश्नः अस्ति, नालन्दा शिक्षणसंस्था केषां शिक्षणं केन्द्रम् आसीत्? प्रश्नम् अत्यन्तं सरलम् अस्ति। भवन्तः जानन्ति एव, भारतस्य सर्वपुरातन विश्वविद्यालयः भवति नालन्दा विश्वविद्यालयः। पुनश्च एतस्य निर्माणम् इदानीम् अभवत् एव। मध्ये वैदेशिकः एतस्य विश्वविद्यालयस्य खण्डं विखण्डितं कृतवन्तः। एतत् नालन्दा विश्वविद्यालयः केषां शिक्षणकेन्द्रं मुख्यतः आसीत्? चार्वाकानां कृते, जैनानां कृते, बौद्धानां कृते, यवनानां कृते। यवनानां कृते तु कदापि न भवति, यतो यवनाः एव एतस्य ध्वंसविध्वंसं कृतवन्तः। अतः पश्यामः चेत् अत्र समुचितविकल्पः भवति नालन्दा विश्वविद्यालयः बौद्धानां कृते एव मुख्यं शिक्षणकेन्द्रम् आसीत्। परवर्ती समये एव भारतं यदि वयं शासनं कर्तुं शक्नुमः तर्हि भारतस्य शिक्षणव्यवस्थां नष्टं करणीयम् इति धिया यवनानां हस्तेन एव अङ्ग्रेजशासकाः एव एतस्य खण्डं विखण्डितं कृतवन्तः। त्यजन्तु एव, इदानीं तु एतस्य निर्माणम् अभवत् एव। नालन्दा शिक्षासंस्था केषां शिक्षणं केन्द्रम् आसीत्? बौद्धानां। परवर्ती बिन्दुः अस्ति, संविधानस्य अष्टमसूचीं किं निर्दिशति? संविधानं जानीमः, भारतस्य संविधानस्य अष्टमसूची किं निर्देशं ददाति? शिक्षाविषयं, भाषाविषयं, बालाधिकारविषयं, मानवाधिकारविषयं। पश्यामः चेत् अत्र समुचितविकल्पः भवति भारतस्य संविधानस्य अष्टमसूची भाषाविषये एव तत्र अष्टमसूचीमध्ये सूचयति। नाम भारतस्य सांविधानिकद्वाविंशतिः भाषाः सन्ति, संविधानस्वीकृतिः प्राप्ता। तत्र इतोपि एका भाषा अस्ति आङ्ग्लभाषा, कदाचित् 22 इति आगच्छति चेत् अपि सम्यक् भवति। यदि विकल्पे 22 न भवतु, यदि 23 भवति, एतदपि शुद्धं भवति। यतो 22 मध्ये आङ्ग्लभाषा नास्ति, किन्तु 22 + 1 अस्ति। एतस्य अर्थं भवति 23 इत्युक्ते किम् अत्र अस्ति? आङ्ग्लभाषा आगच्छति। अतः उभयं विकल्पः सम्यक् भवति। कदापि उभयविकल्पः न प्रदानं करोति, केवलं एतेषु एव एकः भवति। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति भाषाविषयम् इति। अष्टमसूचीमध्ये भाषाविषये एव उल्लिखितः अस्ति। कति भाषाः सन्ति इत्युक्ते 22 अथवा 23 भाषाः सन्ति एव। तथैव 345 तः 355 पर्यन्तम् अपि तत्रापि उल्लिखितः अस्ति। भाषासम्पर्के एव अस्माकं देशस्य राजभाषा, पुनश्च आधिकारिकभाषा, देशस्य राजकीयभाषा, पुनश्च राजकीयलिपिविषये 345 मध्ये उल्लिखितः अस्ति यत् अस्माकं देशस्य भाषा सम्पूर्ण इतः आरभ्य तावत्पर्यन्तम् उल्लिखितः भवति एव। अस्माकं देशस्य राजभाषा हिन्दीभाषा, पुनश्च तस्य लिपि अपि देवनागरी लिपि। एतदपि किञ्चित् स्मरणे स्थापयन्तु एव। परवर्ती प्रश्नः अस्ति, NCF 2005 इत्यस्य अध्यक्षः कः आसीत्? यत् NCF इत्युक्ते नेशनल् करिकुलम् फ्रेम्वर्क् इत्युक्ते शिक्षासम्बन्धीय एका योजना आसीत् एव। नेशनल् करिकुलम् फ्रेम्वर्क् इत्यस्य अध्यक्षः कः आसीत्? प्रोफेसर् यशपाल्, प्रोफेसर् JP नायक्, प्रोफेसर् रामानुजनं, प्रोफेसर् हर्षकुमारः। पश्यामः चेत् अत्र समुचितविकल्पः भवति प्रोफेसर् यशपालः इति। यशपालः एव एतस्य एव नाम अध्यक्षः आसीत्। पश्यामः चेत् यशपाल् महोदयस्य नाम्ना अपि यशपाल् कमिटी अपि अस्ति। इत्युक्ते यशपाल् महोदय अपि किं UGC इत्यस्य अपि अध्यक्षः अपि आसीत्। UGC अर्थात् यूनिवर्सिटी ग्राण्ट् कमिशन् यदस्ति, UGC इत्यस्य अपि अध्यक्षः अपि आसीत्। नाम कदातः कदापर्यन्तं 1986 तः 1991 पर्यन्तम् एतस्य अध्यक्षः अपि आसीत्। पुनश्च 1992 मध्ये अपि NPE मध्ये अपि सः अध्यक्षः अपि आसीत् एव। NCF 2005 इत्यस्य अध्यक्षः कः इत्युक्ते प्रोफेसर् यशपाल् महोदय। परवर्ती प्रश्नः अस्ति, समावेशितशिक्षा केषां कृते वर्तते? समावेशितशिक्षा केषां कृते वर्तते? जनजातिजनानां,
जनजातीनां कृते, दिव्यांगानां कृते, दलितजनानां कृते, त्रयाणामपि। पश्यामः चेत् अत्र समुचितविकल्पः भवति समावेशी इति शब्दस्य अर्थं प्रारम्भिकसमये अवगच्छन्तु। समावेशी इत्युक्ते सर्वेषां कृते समान अधिकारः। तत्र दिव्यांगश्रेणी छात्रः भवति, तत्र SC ST तः एकः छात्रः भवति, दलितसम्प्रदायस्य छात्रः भवति, सर्वे तत्र उपवेष्टाः भवन्ति एव। अतः सम्यक् विकल्पः अत्र भवति त्रयाणां कृते इति। इत्युक्ते समावेशी शिक्षा केषां कृते वर्तते? जनजाति इत्युक्ते जनजातिसम्प्रदायानां कृते भवति। दिव्यमानम् इत्युक्ते दिव्यांगश्रेणी ये खलु किञ्चित् हस्तेन खञ्जा नाम हस्तेन किञ्चित् दुर्बलाः भवन्ति, पादेन खञ्जा भवन्ति, केचन श्रवणबाधिताः भवन्ति, सर्वेषां कृते एव, दलितजनानां कृते सर्वेषां कृते एव एका समावेशी कक्षा भवति एव। परवर्ती प्रश्नः अस्ति शिक्षणे आद्यं सोपानं किं? प्रस्तावना, उद्देश्यभणिति, गृहकार्यं, मधुरवितरणम्। पश्यामः चेत् अत्र नाम शिक्षणे यदि आद्यम् इत्युक्ते प्रथमं प्रारम्भिकं सोपानं पश्यामः चेत् अत्र समुचितविकल्पः भवति प्रस्तावना एव। प्रस्तावनाकौशलमेव शिक्षणे आद्यम् इत्युक्ते प्रारम्भिकसोपानं भवति एव। उद्देश्यकथना प्रस्तावनायाः परमेव उद्देश्य भणति इत्युक्ते उद्देश्यं सः वदति शिक्षकः। अन्ते एव गृहकार्यं प्रदानं करोति। यदि द्वितीयसोपानं भवति चेत् अन्तिमसोपानं भवति अस्माकं गृहकार्यं। कदाचित् छात्रः सम्यक् कार्यं करोति चेत् तस्य कृते मधुरवितरणम् इति कदाचित् योजना भवति। अनेन मधुरवितरणं यदि सर्वदा कुर्मः चेत् कदाचित् छात्राः अपि मधुमेहरोगेण पीडिताः भविष्यन्ति। अतः प्रारम्भिकसोपानं किम् अस्ति? प्रस्तावना एव। प्रस्तावना एव प्रथमम् आद्यं सोपानं भवति एव। परवर्ती बिन्दुः अस्ति आधारभूतशिक्षायाः सिद्धान्तेन असम्बन्धवाक्यं चिनोतु। प्रश्नम् एकवारम् अवगच्छन्तु। आधारभूतशिक्षा आधारयुक्तशिक्षा सिद्धान्तेन सह असम्बन्धवाक्य आधारभूत इत्युक्ते उत्तमविकल्पयुक्तशिक्षा एतेन सह असम्बन्धवाक्य कः भवति? मातृभाषामाध्यमेन शिक्षणं, शारीरिकश्रमः, निःशुल्कशिक्षा, आध्यात्मिकशिक्षा। अत्र पश्यामः चेत् असमीचीनं वाक्यं अशुद्धं वाक्यम् असम्बन्धयुक्तवाक्यं भवति शारीरिकश्रमः। आधारभूतशिक्षायाः सह मातृभाषामाध्यमेन पाठनीयम् इत्यपि नियमः अस्ति। निःशुल्कशिक्षा अपि तत्रापि नियमः भवति। आध्यात्मिकविषये अपि शिक्षा दातव्या इत्यपि नियमः अस्ति। किन्तु तत्र कुत्रापि उल्लिखितं नास्ति यत् शारीरिकछात्राणां कृते श्रमः अपि दानं करणीयं, प्रदानं करणीयम्। अतः सम्यक् विकल्पः अत्र भवति शारीरिकश्रमः इति। नाम आधारभूतशिक्षामध्ये मातृभाषामाध्यमेन पाठनीयं, निःशुल्कपाठनीयम्, आध्यात्मिकशिक्षा अपि दातव्यं। शिक्षायाः नियमाः सन्ति एते सर्वे एव, किन्तु छात्राणां कृते कदापि परिश्रमः न दातव्यः एव। परवर्ती प्रश्नः अस्ति भारते दूरदर्शनम् आश्रितः शैक्षिकपाठः कस्मिन् वर्षे शुभारम्भः? इत्युक्ते दूरदर्शनम् आधारं कृत्वा पाठनीयम् एतादृशी व्यवस्था कदा आरभ्य प्रचलत् एव? 1961, 1962, 1947, 48। पश्यामः चेत् अत्र तु द्वितीयविकल्पत्वं न भवति एव, अत्र तृतीयचतुर्थविकल्पः। अतः सम्यक् विकल्पः अत्र भवति 1962 तमे वर्षे एव एतस्य भारते दूरदर्शन आधारितशैक्षिकपाठस्य प्रारम्भः भवति एव। परवर्ती प्रश्नं पश्यामः कार्यात् कारणं प्रति इति एतद् कस्मिन् शैक्षणविधौ परिपाल्यते? आगमनविधौ, निगमनविधौ, सूत्रविधौ, अनागमविधौ इति चत्वारि विकल्पाः सन्ति एव। कार्यात् कारणं प्रति इति एतद् कस्मिन् शिक्षणविधौ परिपाल्यते? पश्यामः चेत् तत्र मित्राणि सम्यक् उत्तरं भवति आगमनविधिः इति। किम् इति अवगच्छन्तु। अत्र कारणम् इत्युक्ते भवति उदाहरणं, कार्यम् इत्युक्ते क्षम्यतां कारणम् इत्युक्ते अत्र सूत्रं भवति, कार्यात् इत्युक्ते उदाहरणं भवति। उदाहरणतः सूत्रं प्रति एतत् कस्य नियमः भवति? आगमनविधेः नियमः भवति। कार्यात् कारणं प्रति सः कार्यं करोति, अनन्तरं कारणं प्रति गच्छति। प्रारम्भिकसमये उदाहरणानि वदति, अनन्तरं सूत्रं प्रति गच्छति। एतादृशी व्यवस्था कुत्र आगच्छति इत्युक्ते आगमनविधिमध्ये आगच्छति। आगमनविधिः एतस्य इतोपि एकं नाम भवति, तस्य सुगमविधिः भवति, मनोवैज्ञानिकी पद्धतिः भवति, पुनश्च उत्कलप्रदेशे आरोह पद्धतिः इति अपि वदन्ति। आरोह पद्धतिः इति अपि वदन्ति। अत्र किं नियमः अस्ति? प्रारम्भिकसमये छात्राणां कृते उदाहरणं वक्तव्यं, यथा सन्धिपाठनियमः अस्ति। सन्धिपाठनियमं नाम किं करणीयं? प्रारम्भिकसमये उदाहरणं प्रारम्भिकसमये प्रतियुक्त अपि एतस्य योजनेन किं भवति? प्रति प्लस् अपि उभयोः मेलनेन भवति प्रत्यपि इति युक्त आरभ्यः इत्यादयः प्रत्यपि एवं प्रकारेण प्रारम्भिकसमये उदाहरणानि वदति। अनन्तरं वदति इ पुनश्च एतयोः मेलनेन यकारस्य सृष्टिः भवति। एतत् व्याकरणस्य अनुसारं सूत्रं भवति इको यणाचि इति। एतत् प्रारम्भिकसमये उदाहरणतः नियमं प्रति गच्छति, नाम आगमनविधिः भवति एव।
परवर्ती प्रश्न अस्ति अनुशासनं प्रभावयति भौतिकवातावरणं पाठ्यक्रमः दण्डपुरस्कारो पूर्वोक्तत्रयम् इति। अनुशासनं कस्मै प्रभावयति, अनुशासनं कं प्रभावयति इति प्रश्नं करोति एव। पश्यामः चेत् तत्र समुचितविकल्पः भवति अनुशासनं भौतिकवातावरणं प्रभावयति। अनुशासनेन यदि भवामः चेत् अनुशासनं यदि छात्राः भवन्ति चेत् तत्रत्य परिवेशः सम्पूर्णरूपेण सम्यक् भवति। पाठ्यक्रमम् अपि प्रभावयति, दण्डपुरस्कारम् अपि प्रभावयति। अतः सम्यक् विकल्पः भवति पूर्वोक्तत्रयमपि इति। इत्युक्ते अनुशासनं भौतिकवातावरणं प्रभावयति, पाठ्यक्रमं प्रभावयति, दण्डपुरस्कारम् अपि प्रभावयति एव। अतः सम्यक् विकल्पः अत्र पूर्वोक्तत्रयम् इति भवति एव। परवर्ती प्रश्नः अस्ति योग्यशिक्षकस्य गुणविशेषः कः? अध्यापनक्षमता, प्रभाव उत्पादकं व्यक्तित्वं, सदाचारः, त्रयोः अपि। योग्यशिक्षकस्य कः गुणविशेषः? अत्र पश्यामः चेत् समुचितविकल्पः भवति। कः उत्तमशिक्षकः भवति? स अध्यापने योग्यः भवेत् एव, उत्तमरूपेण तस्य पाठनीयमेव। प्रभाव अपि व्यक्तित्वस्य अपि प्रभावः भवेत्, उत्तमरूपेण पाठयति तस्य वार्तां छात्राः न शृण्वन्ति, अतः तस्य व्यक्तित्वम् अपि भवेत् एव। पुनश्च सदाचारी अपि भवेत्। यदि सदाचारी यदि न भवति तेनापि समस्या अस्ति। अतः सम्यक् विकल्पः अत्र भवति त्रयोः अपि इति। इत्युक्ते एकः योग्यशिक्षकस्य समीपे एते गुणाः निश्चयेन भवेत् एव। स विषययुक्तज्ञानी विद्वान् भवेत्, अध्यापने तस्य नाम रुचिः भवेत्, अध्यापनक्षमता भवेत्, प्रभाव उत्पादकी अपि तस्य प्रभावी अपि भवेत्, सदाचारी अपि भवेत्। तेन एव स योग्यशिक्षकः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। सामाजिकनियमैः विचलितः बालकः लोके न उच्यते। यदि सामाजिकनियमात् स किञ्चित् विच्युतः भवति तर्हि छात्राः तं जनं किं वदन्ति, जनाः तं बालं किं वदन्ति? बालापराधी इति किमपि न उच्यते, प्रतिभाशाली इति उच्यते, सामान्येन कथ्यते। सामाजिकनियमात् यदि कश्चन किमपि करोति तर्हि तं वयं बालं किं वदामः? बालापराधी इति न वक्तव्यं। बहुजनाः वदन्ति बालापराधी इति, किन्तु बालापराधी स न भवति एव। यदि अपराधं करोति चेत् स अपराधी भवति, सामाजिकनियमस्य उल्लङ्घनं करोति। इदानीम् एकः बालकः चतुष्पद इत्युक्ते ट्राफिक् मध्ये गच्छति, तत्र नियमस्य उल्लङ्घनं करोति, स बालापराधी अभवत् वा? न। प्रतिभाशाली अपि न भविष्यति, सामाजिकनियमानाम् उल्लङ्घनं करोति अतः प्रतिभाशाली अपि न भविष्यति, सामान्यमपि न भविष्यति। अतः सम्यक् विकल्पः अस्ति किमपि न उच्यते। यदि सामाजिकनियमस्य कश्चन उल्लङ्घनं करोति स किमपि न उच्यते एव। तथैव अपराधं करोति, यदि कस्यचित् हत्यां करोति, कस्यचित् लुण्ठनं करोति तर्हि स बालापराधी भवति केवलम्। अतः अत्र सम्यक् विकल्पः किमपि न उच्यते। तो सामाजिकनियमात् यदि कश्चन लघु दोषं करोति चेत् सः न भवति बालापराधी एव। परवर्ती प्रश्नं प्रति गच्छामः एव। परवर्ती प्रश्नः भवति, क्षणमेकं, प्रवेशपरीक्षा एका कीदृशी परीक्षा अस्ति? एका प्रवेशपरीक्षा कीदृशी परीक्षा भवति? विषमप्रणालीपरीक्षा, व्याकरणप्रणाली, पुनश्च मनोरो-अन्न-प्रणाली, मापनप्रणाली। प्रवेशपरीक्षा एका कीदृशी परीक्षा भवति एव। पश्यामः चेत् तत्र सम्यक् उत्तरं भवति मापनप्रणाली। अनेन छात्रस्य ज्ञानस्य मापनं कर्तुं वयं शक्नुमः एव। विषमप्रणाली इति न भवति। विषम इत्युक्ते तद् डिफिकल्ट् मेथड् अथवा तदेव नास्ति। व्याकरणप्रणाली नास्ति, अण्ट्रान्स्टेड् व्याकरणप्रणाली नास्ति। एतद् मनोरञ्जन इति अस्ति, मनोरञ्जनस्थाने मनोरो-अन्न-प्रणाली इति भवति, एतदपि न भवति। अतः सम्यक् उत्तरं भवति अत्र मापनप्रणाली इति। प्रवेशपरीक्षा एका मापनपरीक्षा नाम रेटिङ्ग् भवति एव। अनेन छात्राणां वयं मापनं कर्तुं शक्नुमः, स कियत् अधीतवान् कियत् न अधीतवान्, तस्य ज्ञानं कियत् अस्ति, एवं प्रकारेण नाम परीक्षा भवति एव। परीक्षणं मूल्याङ्कनम् अत्यन्तं कश्चन महत्त्वपूर्ण अंशः अस्ति। परीक्षणं मूल्याङ्कनविषयं स्वतन्त्रं वीडियो निर्मितवान्, तद् भवन्तः द्रष्टुम् अर्हन्ति। मूल्याङ्कनस्य कश्चन अंशः भवति परीक्षा अपि द्विविधम् अस्ति, एकमस्ति लिखितपरीक्षा, अन्येका भवति मौखिकपरीक्षा। पुनश्च तत्रापि भेदाः सन्ति। लिखितपरीक्षा मध्ये प्रबन्धात्मकपरीक्षा, वस्तुनिष्ठपरीक्षा। प्रवेशपरीक्षाः मुख्यतः कीदृशी भवन्ति इत्युक्ते वस्तुनिष्ठयुक्ताः भवन्ति। यथा एन्ट्रान्स् टेस्ट् मध्ये तत्र 4 विकल्पाः भवन्ति खलु, अतः वस्तुनिष्ठपरीक्षायुक्ता भवति एव। एवं प्रकारेण तद् विशेषसत्रम् अस्ति, तद् भवन्तः अन्यस्मिन् वीडियो मध्ये द्रष्टुम् अर्हन्ति एव। जैनदर्शनानुसारं पुगलात् मुक्तः जीवः कुत्र गच्छति? जैनदर्शनानुसारं पुगलात् मुक्तः जीवः कुत्र गच्छति, किं प्राप्त्य तस्य भवति एव। पश्यामः चेत् तस्य नाम पुगलात् मुक्तः जीवः मोक्षं विन्दाति, मोक्षं प्राप्नोति। पुगलात् यः मुक्तः भवति सः मोक्षम् एव प्राप्नोति एव। परवर्ती प्रश्नः, शैक्षिकसमाजशास्त्रस्य प्रवर्तकः कः? टी.बी. बोट्मोर्, जार्ज् पेन्, डी.बी. दुःखम्। दुःखं तु इति आप्शन् अत्र कथमस्ति अहं तु न जानामि, किन्तु
शैक्षिकसमाजशास्त्रस्य प्रवर्तकः कः अस्ति पश्यामः चेत् अत्र समुचितविकल्पः भवति एव जॉर्ज पेन् महोदय। जॉर्ज पेन् महोदय एव एतस्य शैक्षिकसमाजशास्त्रस्य एव प्रवर्तकः भवति, अतः तस्य नाम्ना एव अपि भवति। एवं प्रश्न बहुवारं पृच्छति कः समाजशास्त्रस्य प्रवर्तकः, शैक्षिकसमाजशास्त्रस्य आवश्यकता अपि किमर्थम् अस्ति, एवं प्रकारेण भिन्नभिन्नप्रश्नाः भवन्ति। एतत् किञ्चित् अधिकं स्मरणे स्थापयन्तु, बहुवारं परीक्षासु पृच्छति जॉर्ज पेन् कस्य शास्त्रस्य प्रवर्तकः इत्युक्ते शैक्षिकसमाजशास्त्रस्य एव प्रवर्तकः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। अत्र एकः शिक्षयः कार्यं नास्ति, शिक्षयः कार्यं नास्ति एतेषु कः शिक्षयः कार्यं न भवति इति पृच्छति एव। सामाजिकपरिष्कारः, सामाजिकतिरस्कारः, सामाजिकनियन्त्रणं, सामाजिकपरिवर्तनं। शिक्षाद्वारा वयं किं किं कर्तुं शक्नुमः इत्युक्ते समाजस्य परिष्कारं, समाजे परिवर्तनानि आनेतुं शक्नुमः एव, संशयः नास्ति एव। सामाजिकपरिष्कारः भवितुम् अर्हति। शिक्षाद्वारा वयं समाजे नियन्त्रणं कर्तुं शक्नुमः। ये उच्चाधिकारिणः भवन्ति ते शिक्षिताः भवन्ति, यथा IAS ऑफिसर् जनाः सन्ति, अतः समाजं नियन्त्रणं कर्तुं ते शक्नुवन्ति। समाजं परिवर्तयितुमपि शक्नुमः वयं, शिक्षाद्वारा वयं समाजं परिवर्तयितुमपि शक्नुमः। किन्तु अत्र नास्ति इति पृच्छति तर्हि सम्यक् विकल्पः भवति सामाजिकतिरस्कारः। समाजं तिरस्कारं वयं कर्तुं न पारयामः इत्युक्ते शिक्षायाः यदि किमपि कार्यं नास्ति तर्हि तदेव वर्तते सामाजिकतिरस्कारः इति। शिक्षा एतत् कार्यं न भवति एव, समाजस्य परित्यागः करणीयः एवं नियमः शिक्षाक्षेत्रे नास्ति एव। सामाजिकतिरस्कारः एव अत्र समुचितविकल्पः भवति एव, यतोहि शिक्षायाः कश्चन अंशः न वर्तते। सामाजिकपरिवर्तनं, सामाजिकनियन्त्रणं, सामाजिकपरिष्कारः इति सर्वे एव शिक्षायाः अंशाः वर्तन्ते एव। परवर्ती प्रश्नं प्रति गच्छामः। भवतः पारिपार्थिकैः सह भवतः व्यवहारः कीदृशः। पारिपार्थिक इत्युक्ते भवतः नाम छात्रैः सह भवतः पारिपार्श्विके ये जनाः सन्ति तैः साकं भवतः व्यवहारः कीदृशः। अतीव मधुरः, उत्तमनागरिकवत्, सामान्यः, असामान्यः। यदि वयं समाजे निवसामः, समाजे तिष्ठामः, अस्माकं व्यवहारः अन्यजनैः साकं कथं भवेत् एव, उत्तमः भवेत् एव। यदि वयं सामाजिकजनैः साकं यदि उत्तमरूपेण व्यवहरामः तर्हि वयं किं भवति नाम ते अपि अस्माभिः सह उत्तमरूपेण व्यवहारं करिष्यन्ति। अहं यदि नाम मम पारिवारिक अथवा समाजे जनाः सन्ति तैः साकं यदि कठोररूपेण यदि व्यवहरामि तर्हि ते अपि मया साकं तथैव व्यवहरिष्यन्ति। अतः सर्वदा मम ध्यानं भवेत् उत्तमनागरिकवत् एव व्यवहारं करणीयम्। उत्तमनागरिकस्य समीपे एव उत्तमनागरिक अतीव मधुरेण अपि वार्तालापं करोति, आवश्यकसमये कठोर अपि भवति, सामान्यरूपेण अपि व्यवहरति, असामान्यं तु कदापि न भवति। अतः सम्यक् विकल्पः अत्र भवति उत्तमनागरिकवत्। एकः उत्तमजनः नाम पारिपार्श्विके स्थानेन सह सर्वदा उत्तमनागरिकवत् एव व्यवहरति एव। परवर्ती विकल्प प्रश्न अस्ति। एकः छात्रः भवतः कक्षायाम् एव यदि कोलाहलं जनयति तर्हि भवान् किं करोति। कश्चन छात्रः अस्ति, चिन्तयन्तु भवान् एकः शिक्षकः भवतः कक्षायाम् एकः छात्रः किं करोति, अत्यधिकं कोलाहलं करोति। तस्य कोलाहलसमये भवान् किं करिष्यति। सः कोलाहलं करोति तदानीं किं करणीयमस्ति। तं वारयति, योगासनं कारयामि, सम्यक् सज्जीकृत्वा पाठयामि, चाकलेहं ददामि। छात्रः अस्ति, कक्षायां यदि कोलाहलं करोति, भवान् शिक्षकः अस्ति, इदानीं किं करणीयमस्ति, किमर्थं कोलाहलं करोति, प्रारम्भिकसमये तद् ज्ञातव्यमेव। एतद् भवति निवारणशिक्षा इति, अथवा उपचारात्मकशिक्षा। किमर्थम् उपचारात्मकशिक्षा इति भवति एव। प्रारम्भिकसमये तद् किं भवति, उपचारात्मकशिक्षा इति। उपचारात्मक किं कथं कुर्मः, निदानं तस्य कथं कुर्मः, निदानात्मकक्षमता भवति शिक्षकस्य समीपे। सः किं कथं करिष्यति, प्रारम्भिकसमये सः किञ्चित् सज्जीं कृत्वा पाठयति, छात्रस्य अवबोधनं न भवति, अतः सः किं करोति, कोलाहलं करोति। इदानीं मम किं करणीयं, किञ्चित् सज्जीकृत्वा पाठनीयं, यथा तस्य बोधनं भविष्यति। तथापि यदि सः न शृणोति व्यक्तिगतरूपेण आहूय बोधनीयं। तथापि न शृणोति चेत् किं करणीयम्, इदानीं प्राचार्यस्य समीपे गन्तव्यं, तस्मै सूचनीयं। तथापि न शृणोति, इदानीं परिवारजनानां कृते वक्तव्यम्। एतावत्पर्यन्तं छात्रः उत्तमः भवति। तथापि यदि न भवति तर्हि परिवारजनात्, प्राचार्यात् अनुमतिं नीत्वा दण्डं प्रदानं करणीयमेव, अन्यथा तस्य समाधानं न भवति। किन्तु एतावत्पर्यन्तं मनोवैज्ञानिकानां मतानुसारं यदि प्रारम्भिकसमये भवान् सज्जीकृत्वा पाठयति, अनन्तरं तस्मै व्यक्तिगतरूपेण सूचयति, पुनश्च यदि अनन्तरं तस्य विषये प्राचार्यं सूचयति, परिवारजनान् सूचयति, तावदभ्यन्तरे छात्रः सम्यक् भवति एव। अतः सम्यक् विकल्पः अत्र भवति सम्यक् सज्जीकृत्य पाठयामि इति। परवर्ती प्रश्नं प्रति गच्छामः। कक्षायां पाठितपाठ्यांशं यदि छात्रः न अवगच्छति तर्हि भवान् किं करोति। इदानीं पश्यतु, अहं पाठयामि कञ्चित् विषयम्, इदानीं भवन्तः यदि न अवगच्छन्ति तदर्थं मम किं करणीयम्। अग्रिमपाठं
ससन्दर्भ्य पाठयामि, गृहकार्यं दास्यामि, पाठ्यांशं पुनः स्पष्टीकरोमि, ततो निर्गच्छामि। यदि मम कक्षायां कश्चन छात्रः यदि अहं यत् पाठयामि तद् न अवगच्छति, तदर्थं मम किं करणीयः, पाठ्यांशं पुनः स्पष्टीकरणीयः एव। स न अवगच्छति, तस्य कारणं ज्ञातव्यं, कारणं ज्ञात्वा पाठ्यांशं पुनः स्पष्टीकरणीयमेव। यथा इदानीम् अहम् एतत् प्रश्नम् उपस्थापितवान्, भवन्तः यदि एतस्य प्रश्नस्य यदि भवतः समाधानं न भवति, भवन्तः वदन्ति चेत् अहं किं करोमि, पुनश्च एतत् प्रश्नं किञ्चित् स्पष्टतां करोमि एव। पूर्वपाठम् इत्युक्ते शिक्षणाभिरुचिं पाठयामि, पूर्वपाठं व्याकरणं प्रति न गच्छामि, गृहकार्यं तु न दास्यामि, भवन्तः प्रश्नान् पृच्छन्ति अतः तु बहिर्न गच्छामि, अतः सम्यक् विकल्पः भवति पाठ्यांशं पुनः स्पष्टीकरोमि इति। परवर्ती प्रश्नं प्रति गच्छामः। निरुपचारिकशिक्षायाः अधिकरणम् इदं। निरुपचारिकशिक्षा त्रिविधं भवति। शिक्षणसंस्था एकं भवति औपचारिक, अन्यम् एकं भवति अनौपचारिक, अन्यम् एकं भवति निरुपचारिक। औपचारिक की भवति, विद्यालयः भवति, उच्चविद्यालयः भवति, विश्वविद्यालयः भवति, एतत् सर्वं भवति औपचारिक एव। अनौपचारिकम् इत्युक्ते किं, ये खलु डिस्टेन्स् कोर्स् भवति, यथा इग्नो भवति। इग्नु इति संस्था भवन्ति, भवन्तः किं कुर्वन्ति, गृहे स्थित्वा एव पठन्ति, कदाचित् केवलं परीक्षार्थं गच्छन्ति, एतद् भवति अनौपचारिक। ओपेन् यूनिवर्सिटी भवति खलु, किन्तु निरुपचारिक इत्युक्ते अत्र औपचारिकं नास्ति, नाम अनौपचारिकं नास्ति, अत्र नियमः नास्ति। भवन्तः इतः यदा कदापि समागमिष्यति, भवतः चिन्तनानुगुणं भवन्तः इतः एव ज्ञानम् आहरणं करिष्यन्ति, अतः सम्यक् विकल्पः अत्र भवति धार्मिकसभा इति। निरुपचारिकशिक्षायाः अधिकरणम् इत्युक्ते पाठ एकं भवति धार्मिकसभा इति। ज्ञातवन्तः इति चिन्तयामि, औपचारिकं नाम किम्, अनौपचारिकं नाम किं, निरुपचारिकं नाम किम् इति। धार्मिकसभा भवितुम् अर्हति, दूरदर्शनात् अपि भवितुम् अर्हति, दूरवाणीतः भवितुम् अर्हति। इत्युक्ते दूरदर्शने चलच्चित्रं पश्यति, ततः यदि किमपि विषयं पठति चेत् सर्वम् एव निरुपचारिकशिक्षया अंशः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। का शिक्षणविधिः मानसिकरूपेण दुर्बलानां बालानां शिक्षणाय सर्वोत्तम इति गण्यते। सूत्रणविधिः, सूत्रविधिः, परियोजनाविधिः, प्रदर्शनविधिः, व्याख्याविधिः। नाम एतेषु का शिक्षणविधिः मानसिकरूपेण ये छात्राः दुर्बलाः सन्ति, ये छात्राः किञ्चित् दुर्बलाः सन्ति, तेषां कृते उत्तमं भवति, सर्वोत्तम इति गण्यते। सूत्रं केवलं सूत्रं वदामः वा, ये खलु मानसिकरूपेण किञ्चित् दुर्बलाः सन्ति तेषां कृते सूत्रं वदामः वा, न भवति उत्तमः। परियोजनाविधिः, योजनां कृत्वा पाठयामः वा, प्रदर्शनं कृत्वा पाठयामः वा, व्याख्याविधिः पाठयामः वा। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव परियोजनाविधिः इति। परियोजनाविधिमध्ये किं भवति, तत्र भवन्तः योजनां कृत्वा पाठयति, आवश्यकसमये भवन्तः तत्र प्रदर्शनं करिष्यति, यदि सम्भवति चेत् तत्र व्याख्यामपि करिष्यति, सूत्राणां प्रयोगः करिष्यति, अतः सम्यक् विकल्पः अत्र भवति परियोजनाविधिः इति। परियोजनाविधिद्वारा वयं मानसिकक्षेत्रे दुर्बलछात्राणां कृते सम्यक् रूपेण पाठयितुं शक्नुमः एव। परवर्ती प्रश्नः अस्ति, वैदिककाले शिक्षाग्रहणाय वयः क्रमः कः। वैदिककाले शिक्षाग्रहणस्य कः क्रमः आसीत् एव। प्रथमबाल्यात् एव 25 मध्ये, 25तः 50 मध्ये, 50तः 57 मध्ये, क्षम्यतां 75 अभ्यन्तरे अथवा 75तः 100 अभ्यन्तरे। पश्यामः चेत् अत्र समुचितविकल्पः भवति प्रथमविकल्पः एव। वैदिककाले इति न, इदानीमपि शिक्षाग्रहणस्य क्रमः पश्यामः चेत् बाल्यात् एव 25 अभ्यन्तरे एव अधिकाधिकछात्राः पठन्ति एव। तृतीयवर्षे एव प्रवेशं कुर्वन्ति प्रायः केजी मध्ये, अनन्तरं 25 अभ्यन्तरे तेषां PhD इत्यादिकं समाप्तं भवति, तदुपरान्तमपि पठन्ति छात्राः, तत्र अस्माकं न गणनीयमेव, किन्तु प्रथमतः बाल्यात् एव 25 पर्यन्तमेव अस्माकं शिक्षाक्रमः अस्ति एव। वैदिककाले अपि तदेव आसीत्, इदानीमपि तदेव अस्ति एव। परवर्ती प्रश्नः अस्ति, कस्मात् संस्कारात् परं बटुः इति भवति एव। बटुः इत्युक्ते शिशुः इति भवति एव। बटुः शिक्षां गृह्णाति स्म, कस्मात् संस्कारात् परं। कः संस्कारः अस्ति, यस्मात् संस्कारात् परमेव बालः किं करोति, नाम शिक्षाग्रहणं करोति एव। गर्भधानसंस्कारात् परं, पुंसवनसंस्कारात् परम्, अन्नपाशान्नसंस्कारात् परम्, उपनयनसंस्कारात् परम्। पश्यामः चेत् मित्राणि अत्र समुचितविकल्पः भवति एव। पूर्वमपि प्रथमसेट् मध्ये अहम् उक्तवान् एव, कस्मात् संस्कारात् परम् इत्युक्ते उपनयनसंस्कारात् परम् एव छात्रः किं करोति, शिक्षाग्रहणं करोति। उपनयनसंस्कारः कुत्र भवति, नाम विद्यालये भवति, शिक्षानुष्ठाने आश्रमे भवति, शिक्षकः तत्र गुरुः एव उपनयनं करोति एव।
विकल्पत्र भवति उपनयनसंस्कारात् परम् इति। उपनयनसंस्कारात् परमेव भवति एव। गर्भधारणसंस्कारः यदा शिशुः गर्भे भवति तदा एव एषः संस्कारः प्रचलति एव। शिशुः यदा किञ्चित् वयः भवति तदा एव अन्नपाशान्नसंस्कारः भवति। उपनयनसंस्कारात् परमेव सः विद्याध्ययनं वेदाध्ययनम् इत्यादिकं करोति एव, प्रारम्भं करोति एव। परवर्ती प्रश्नः अस्ति वैदिकशिक्षा सम्पर्कादेव प्रश्नः पुनश्च अस्ति एव। शिक्षायां गुरुकुलपरम्परायाः प्रणेता कः? नाम गुरुकुलेषु प्रारम्भिकसमये कः शिक्षादानं प्रारम्भं कृतवान् एव? व्यासदेवः, गान्धीमहोदयः, दयानन्दः, विवेकानन्दः। शिक्षायां गुरुकुलपरम्परायाः प्रणेता कः इति प्रश्नं करोति एव। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव दयानन्दः इति। दयानन्दमहोदयः एव गुरुकुलपरम्परायाः प्रारम्भं करोति एव। पूर्वं व्यासदेव एतेषां समये परम्परा तु आसीत् एव, किन्तु आधुनिकसमाजे गुरुकुलस्य नाम प्रारम्भः तस्मिन् समये एव दयानन्दसरस्वतीमहोदयः एव प्रारम्भं करोति एव। अतः सम्यक् विकल्पः अत्र भवति तृतीयविकल्पः स्वामी दयानन्दः इति। आर्यसमाजस्य अपि प्रतिष्ठाता भवति। आर्यसमाजमाध्यमेन एव सः शिक्षायाः प्रचारप्रसारं करोति। अतः सम्यक् विकल्पः भवति अत्र दयानन्दः इति। प्रश्नः कदाचित् भवितुम् अर्हति एव आर्यसमाजस्य प्रणेता कः इति। वैदिककाले शिक्षा कस्य अधीना आसीत्? वैदिकयुगे शिक्षा नाम केषाम् अधीने एव आसीत् शिक्षाव्यवस्था? ब्राह्मणस्य, क्षत्रियस्य, वैश्यस्य, शूद्रस्य। अत्र पश्यामः चेत् अत्र समुचितविकल्पः भवति ब्राह्मणः, क्षत्रियः, वैश्यस्य, शूद्रस्य। अत्र वैदिककाले एव ब्राह्मणस्य अधीने एव अस्माकं शिक्षाव्यवस्था एव आसीत्। तत्र ब्राह्मणः अथवा गुरुरूपेण एव सः नाम उच्यते स्म। सः एव छात्रान् तस्मिन् काले पाठयन् आसीत् एव। अतः सम्यक् विकल्पः अत्र भवति ब्राह्मणस्य अधीने एव वैदिककालस्य शिक्षाव्यवस्था आसीत् इति। क्षत्रियस्य समीपे युद्धस्य व्यवस्था आसीत्, वैश्यस्य समीपे एव व्यवसायस्य व्यवस्था आसीत्, शूद्रस्य समीपे सहायताकरणस्य एव व्यवस्था आसीत् एव। अतः सम्यक् विकल्पः भवति ब्राह्मणस्य इति। ब्राह्मणस्य समीपे एव वैदिककाले शिक्षा अधीना एव आसीत् एव। विकल्पः अत्र भवति ब्राह्मणस्य अधीने इति। परवर्ती प्रश्नं पश्यामः प्राचीनसंस्कृतेः मूल आधारः कः आसीत्? प्राचीनसंस्कृतिमध्ये अस्माकं मूल आधारः कः आसीत्? धनं, धर्मः, व्यापारः, राजनीतिः इति। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव प्राचीनसंस्कृतिमध्ये अस्माकं मूल आधारः आसीत् एव धर्मः इति। पुरुषार्थचतुष्टयम् इति प्राप्तिः एव अस्माकं प्राचीनशिक्षाक्षेत्रे मूलं लक्ष्यमासीत् एव। अर्थात् सम्यक् विकल्पः अत्र भवति धर्मः इति। इदानीन्तनसमये नाम संस्कृते अस्माकं मूल आधारः धनं भवति, व्यापारः भवति, राजनीतिः भवति, किन्तु प्राचीनकाले धर्मरक्षा एव अस्माकं मुख्यं लक्ष्यम् आसीत् एव। अग्रिमं प्रश्नं प्रति गच्छामः। वैदिककाले शिक्षाप्रदानं किं प्रकारकम् आसीत्? वैदिककालस्य अस्माकं या शिक्षाव्यवस्था आसीत् सा कीदृशी आसीत् एव? मौखिकं, लिखितं, साङ्केतिकं किमपि न। पश्यामः चेत् अत्र समुचितविकल्पः भवति वैदिककालस्य अस्माकं शिक्षाव्यवस्था मौखिकम् एव आसीत् एव। मौखिकरूपेण एव तस्मिन् समये अस्माकं शिक्षा नाम व्यवस्था प्रचलनम् आसीत्। शिक्षकः अपि समागत्य तत्र भिन्नभिन्नरीत्या अपि पाठयन् आसीत्। इत्युक्ते तत्र लिखनस्य व्यवस्था न आसीत्, तत्र पारायणव्यवस्था आसीत्। शिक्षकः समागत्य तत्र विषयान् पारायणं करोति, अनन्तरं छात्राः अपि उपविश्य तमेव विषयं पारायणं कुर्वन्तः आसन् एव। अतः सम्यक् विकल्पः अत्र भवति मौखिकम् इति। मौखिकरूपेण सर्वाः प्रक्रियाः एव प्रचलन् एव आसीत् एव। विद्या अध्ययनस्य समाप्तेः परवर्ती संस्कारः कः? उपनयनं, सीमन्तोन्नयनं, समावर्तनं, चूडाकरणम्। इदानीमपि चलति। इदानीमपि भवति नाम शिक्षा यस्मिन् दिवसे समाप्तं भवति, पाठ्यदानं यस्मिन् दिवसे समाप्तं भवति, तदुपरान्तदिवसे एव छात्राः किं पालयन्ति? फेर्वेल् प्रदानं कुर्वन्ति एव। फेर्वेल् इति इदानीं या प्रक्रिया अस्ति तदपि पूर्वमपि इत्युक्ते वैदिकयुगे अपि आसीत्। तस्य भिन्ननाम आसीत् समावर्तन उत्सवम् इति। इदानीमपि पालयन्ति। विद्या अध्ययनस्य समाप्तेः परवर्ती संस्कारः आसीत् समावर्तनम् इति। तस्मिन् दिवसे छात्राः अथवा विद्यार्थिनः गुरूणां कृते गुरुदक्षिणां प्रयच्छन्ति, पुनश्च तेषां ततः आशीर्वादं स्वीकृत्य अन्यत्र गच्छन्ति। अतः तदेव आसीत् एव विद्या अध्ययनस्य समाप्तेः परवर्ती संस्कारः समावर्तनसंस्कारः। उपनयनसंस्कारात् परम् एव विद्या अध्ययनस्य प्रारम्भं भवति एव। अतः सम्यक् विकल्पः समावर्तनम् इति। परवर्ती प्रश्नः अस्ति पुराकाले वेदाभ्यासात् परं बालकः किम् इति सम्बोधयति? प्राचीनकाले वेद अध्ययनम् एव अस्माकं मुख्यं लक्ष्यमासीत्। वेद अध्ययनात् परं बालः किम् उच्यते एव? द्विजः, ब्रह्मचारी, क्षत्रियः, विप्रः। ब्राह्मणसम्बन्धे अपि एका उक्तिः अपि प्रसिद्धा अस्ति। बाल्यात् जायते शूद्र, उपनयनात् भवेत् विप्र, वेद अध्ययनात् भवेत् द्विजः,
क्षम्यतां पङ्क्तिद्वयं किञ्चित् पङ्क्तिद्वयम् अत्र तत्र भवत्येव जन्म जायते शूद्रः उपनयनात् भवेद् द्विजः वेद अध्ययनात् भवेद् विप्र ब्रह्मं जानति इति ब्राह्मणः कथनस्य अभिप्रायः भवति अत्र श्लोके एव तस्य उत्तरं भवति जन्मात् प्रत्येकः जीवः नाम शूद्रः एव भवति एव अनन्तरम् उपनयनकर्मात् परं सः किं भवति द्विजः इति उच्यते एव प्रारम्भिकसमये शूद्रः भवति उपनयनकर्मात् परं द्विजः इति भवति अनन्तरं यदा वेद अध्ययनं करोति तदा सः किं भवति विप्रः इति भवति यदा अन्तिमसमये सः ब्रह्मं जानाति तदा सः भवति ब्राह्मणः अतः सम्यक् विकल्पादि यत्र पश्यामः चेत् तत्र समुचितविकल्पः भवति एव विप्रः इति विप्रः एव उच्यते एव परवर्ति प्रश्नं प्रति गच्छामः सह न भवतु सह न भुनक्तु सह वीर्यं करवावहे तेजस्विनावधितमस्तु मा विद्युषावहे इति इयम् उक्तिः कुत्र लभ्यते केनोपनिषदे ईशोपनिषदे कठोपनिषदे बृहत् आरण्यकोपनिषदे इति पश्यामः चेत् तत्र समुचितविकल्पः भवति एव कठोपनिषदे इति यतोहि कठोपनिषदे एव एतद् वाक्यमेव अस्ति कठोपनिषदं भवति जन्मनचिकेतायाः संवादविषये एव उल्लिखितः भवति एव कठोपनिषदे सम्यक् विकल्पः अत्र भवति कठोपनिषद इति परवर्ति प्रश्नं प्रति गच्छामः अन्तिमप्रश्नः अस्ति प्राचीनकाले विद्यालयाः खलु इमे प्राचीनकाले विद्यालय कुत्र आसीत् विद्यालयस्य व्यवस्था कुत्र आसीत् वृक्षः ऋषीणाम् आश्रमाः राजगृहाणि अत्युत्तमानि भवनानि इदानीम् अत्युत्तमानि भवनानि सन्ति एव प्राचीनकाले नाम उत्तमभवनानि एव न आसमेव इदानीमेव विद्यालयः स्मार्ट् स्कूल् भवति पुनश्च ओएबि इत्यादि इत्यादि भिन्नभिन्न भवन्ति उत्तमानि भवन्ति इदानीं सन्ति अतः अयं विकल्पः न भवति एव प्राचीनकाले विद्यालयः कुत्र आसीत् इत्युक्ते ऋषीणाम् आश्रमः एव आसन् एव ऋषीणाम् आश्रमे एव विद्याध्ययनार्थम् उत्तमव्यवस्था कदाचित् ऋषि नीत्वा छात्रान् वृक्षस्य अधः संस्थाप्य पाठयन् आसन् कदाचित् राजगृहेषु तु व्यवस्था एव न आसीत् सम्यक् विकल्पत्र भवति ऋषीणाम् आश्रमः इति एव मित्राणि एते एव अद्यतन केचन प्रश्नाः आसन् येषां विषये सम्पर्के चर्चां सम्प्रति कृतवन्तः पुनश्च मिलामः आगामि सत्रे तावत्पर्यन्तं विरमामि जयतु भारतं वधु संस्कृतं वन्दे मातरं धन्यवादः मित्राणि।